जय श्री राम। शत्रु पर्व। पर्व पर्वणी परवाण। पर्व पर्वणी परवाण। पर्वणा पर्वभ्याम पर्वभिः। पर्वणे पर्वभ्याम पर्वभ्यः। पर्वणः पर्वभ्याम पर्वभ्यः। पर्वणः पर्वणोः पर्वणाम्। पर्वणि पर्वणोः पर्वस्। हे पर्वण, हे पर्वणि, हे पर्वाणि। अधुना सर्वसामिभक्ति नाम वाक्याभ्यास। फाल्गुन पूर्णिमायां किं पर्व भवति? फाल्गुन पूर्णिमायां होलिका दहनं भवति। श्रावणी पूर्णिमायां के पर्वणि भवतः? श्रावणी पूर्णिमायां संस्कृत दिवसः रक्षाबंधनं च एते पर्वणि भवतः। अस्माकं देशे बहूनि पर्वाणि भवन्ति। विजय पर्व वयम् आचरामः। वयम् पर्वाणि प्रतीक्षामहे। पर्वभिः प्रसन्नता भवति। पर्वभ्यः गृहद्वारं सुसज्जीक्रियते। पर्वभ्यः ऋते उल्लासः कदा भवति? पर्वणां दिवसाः आनन्ददायकाः वर्तन्ते। पर्वसु मिथः आनन्दं वितरामः। हे पर्वाणि, सदा सुखकरं भवत सर्वेभ्यः। जयतु संस्कृतं, जयतु भारतम्।